स्व आश्रमं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुम् एव समाश्रयेत्। अनन्याश्चिन्तयन्तो ये सुलभं परमं सुखं तस्मात् सर्वप्रयत्नेन गुरोः आराधनं कुरु। गुरुवक्त्रे स्थिता विद्या गुरुभक्त्यौ च लभ्यते त्रैलोक्ये स्फुटवक्तारो देवर्षि पितृमानवाः। गुकारश्च अन्धकारो हि ऋकारः तेजः उच्यते अज्ञानग्रासकं ब्रह्म गुरुः एव न संशयः। गुकारश्च अन्धकारस्तु ऋकारः तत् निरोधकृत् अन्धकार विनाशित्वात् गुरुः इत्यभिधीयते। गुकारश्च गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वात् गुरुः इत्यभिधीयते। गुकारः प्रथमो वर्णः मायादिगुणभासकः ऋकारः अस्ति परं ब्रह्म मायाभ्रान्तिविमोचकम्। एवं गुरुपदं श्रेष्ठं देवानाम् अपि दुर्लभं हा हा हूः गणैः च एव गन्धर्वाद्यैः च पूजितम्। ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः परं गुरोः आराधनं कुर्यात् सजीवत्वं निवेदयेत्। आसनं शयनं वस्त्रं वाहनं भूषणादिकं साधकेन प्रदातव्यं गुरुसन्तोषकारणम्।